दशकम् 87 कुचेलनामा भवतः सतीत्यतां गतः स सान्दीपनिमन्दिरे द्विजः त्वदेकरागेण धनादिनिस्पृहो दिनादिनिन्ये प्रशमी गृहाश्रमे समानशीलापि तदीयवल्लभा तथैव नोचित्तजयं समेयुषे कदाचिदूचे पतवृद्धिलब्धये रमापति किं न सखा निषेव्यते इतीरितोऽयं प्रेयाक्षुधार्तया जुगुप्समानोऽपि धने मदावहे तदा त्वदालोकनकौतुकाद्ययो वहन् पटान्ते पृथुकानुपायनं गतोऽयमाश्चर्यमयीं भवत्पुरीं गृहेषु शैभ्या भवनं समेयिवान् प्रविश्य वैकुण्ठमिवापनिर्वृतिं तवातिसम्भावनया तु किं पुनः प्रपूजितं तं प्रेया च वीजितं करे गृहीत्वा कथय पुरा कृतं यदिन्दनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने त्रपाजुषोऽस्मात् पृथुकं बलादद प्रगृह्य मुष्टौ सकृदाशिते त्वया कृतं नन्वयतेति सम्भ्रमाद् रमा किलोपेत्य करं रुरोधते भक्तेषु भक्तेन समानितस्त्वया पुरीं वसन्ने कनिशां महासुखं बतापरे दुर्द्रविणं विनाययो विचित्ररूपस्तव कल्वनुग्रहः यदि ह्ययाचिष्य मदास्य जच्युतो वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नधी पुनः क्रमादपश्यन् मणिदीप्रमालयं किं मार्गविभ्रंश इति भ्रमन् क्षणं गृहं प्रविष्टः सददर्श वल्लभां सखीपरीतां मणिहेमभूषितां बुबोध च त्वत्करुणां महाद्भुतां सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिपरो मृतं ययो त्वमेव मापूरितभक्तवाञ्छितो मरुत्पुराधीशहरस्वमे गदान् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।